हमारे ये अध्यक्ष के रूप में विराजमान है आचार्य हंसधर झा जी, और विशिष्ट अतिथि के रूप में विराजमान है हमारे परिसर के ही जयपुर परिसर के सेवानिवृत्त आचार्य सोहनलाल पांडे जी, हमारे विभाग के वरिष्ठ आचार्य गोविंद पांडे जी, आचार्य नीलाभ तिवारी जी, आचार्य सोमनाथ जी, आचार्य कछवाहा जी एवं अन्य हमारे प्राध्यापकगण, छात्र एवं छात्राओं। सबसे पहले मुझे तो आप जैसा कि आप सुन रहे होंगे कि मुझे कहा गया है कि आप इन लोगों का स्वागत कीजिए। मैं स्वागत क्या कर सकता हूं? सबसे पहले तो मैं इस केंद्रीय संस्कृत विश्वविद्यालय के जो हमारे कुलपति हैं, मैं सबसे पहले संरक्षक के रूप में विराजमान है। मैं उनको अपने संस्था की ओर से एवं हम सभी अपने प्राध्यापकगण, अध्यापकगण, प्राध्यापिकागण, कर्मचारी की ओर से एवं शिक्षा शास्त्र विभाग से मैं उनका नमन करता हूं। मैं स्वागत करता हूं इस कड़ी में जो आज के अध्यक्ष है, इस परिसर के निदेशक आचार्य हंसधर जी। मैं उनको स्वागत क्या करूं, वो तो हर हमेशा ज्योतिष विभाग के मूर्धन्य होते हुए भी शिक्षा पर उनका इतना अधिकार है कि हम लोग अपने अधिकार से उनको शिक्षा विभाग में लाया हूं, और वो इस तरह से मुझे आज आदेशित करेंगे, इस कार्यक्रम को सुशोभित करेंगे। वो उनके जो वाणी में, जो भाषण में ओज है, वो आपको सुनने को मिलेगा। अतः मैं अपनी तरफ से, इस संस्था की तरफ से और शिक्षा विभाग की तरफ से आचार्य हंसधर जी का स्वागतम, सुस्वागतम, सुशोभित करता हूं। मैं आचार्य सोहनलाल पांडे जी का तो एकदम करीब से मैं जानता हूं, उनके साथ मैं कार्यरत था। मैं जयपुर में भी उनको देखा हूं, उनकी कार्यशैली को मैं वहां क्या कहते हैं जम्मू में भी देखा था। हमारे उस समय भी विभागाध्यक्ष थे जम्मू में वो। तो उनकी जो कार्यशैली है और जो हमारा ये आज शैक्षिक अनुसंधान के ऊपर 2 दिवसीय कार्यशाला है, उसमें ये बहुत अच्छे तरीके से, बहुत सुनियोजित ढंग से ये हमारे बच्चे को आदेशित करेंगे, समझेंगे, क्योंकि ये इतने इसमें निपुण है कि मुझे भी यदि कोई कभी कठिनाई होती थी तो मैं इन गुरुजी को दूरभाष पर मैं वार्तालाप करता था और मैं पूछता था कि सर देखिए, एक बच्चा का जो है सो हमारे अंदर में ये टॉपिक लिया है, इसका सिनॉप्सिस बनाना है, उसमें थोड़ा टूल के बारे में आप मुझे समझाइए कि मैं उसको समझाऊंगा। बहुत प्यार से हमें अपना अमूल्य समय दे करके, उस समय में भी जब जयपुर परिसर में थे और हमारे जब ये चाहे शिक्षा आचार्य के छात्र हों या मान लीजिए कि
शिक्षा विद्या वारिधि के छात्र हों, पीएचडी के छात्र को भी मैं जब कभी इनके लिए मैं पूछता था तो हमें वो बहुत अच्छे तरीके से बताते थे। इसलिए मैं अपने इस अतिथि को, बल्कि अमूल्य अतिथि को अपनी तरफ से, अपनी संस्था की तरफ से और विभाग के तरफ से मैं उनका अभिनंदन करता हूं, वंदन करता हूं, स्वागत करता हूं, सुस्वागत करता हूं। मैं स्वागत करता हूं हम अपने विभाग के वरिष्ठ आचार्य हमारे गोविंद पांडे जी का, जो इस विषय में शिक्षा आचार्य विषय में जो अनुसंधान का पत्र है उसमें ये दोनों आदमी निपुण है, आचार्य गोविंद पांडे जी और वरिष्ठ आचार्य नीलाभ तिवारी जी। तो मैं इन दोनों आचार्यों को, क्योंकि ये पढ़ाने के अतिरिक्त भी जब इनको समय मिल जाता है तो उस समय ये हर हमेशा बच्चे के विकास के लिए, उनके संवर्धन, कार्य संवर्धन में तत्पर रहते हैं। तो मैं हृदय से अपनी संस्था की तरफ से, मैं अपनी तरफ से आचार्य गोविंद पांडे जी का मैं बहुत बहुत स्वागत करता हूं, अभिनंदन करता हूं, वंदन करता हूं। आचार्य नीलाभ तिवारी जी बच्चे को बहुत दिनों से हर हमेशा इस अनुसंधान में संलग्न रहते हैं और नए से नए, मॉडर्न से मॉडर्न जितना हो सकता है हमारे नीलाभ तिवारी जी उन टॉपिक को बच्चे को दे करके और बच्चे को सुनियोजित ढंग से इस अनुसंधान के विषय में पढ़ाते हैं, ज्ञान देते हैं। मैं आचार्य नीलाभ तिवारी जी का बहुत बहुत हार्दिक स्वागत, अभिनंदन करता हूं। मैं अपने विभाग में आचार्य सोमनाथ जी का, आचार्य अशोक कुमार कछवा जी का अभिनंदन करता हूं, स्वागत करता हूं कि ये जो अभी कार्यशाला चल रहा है द्विदिवसीय, उसमें हमारे सभी प्राध्यापकगण संलग्न है और मैं उनका भी स्वागत करना चाहता हूं। जो मान लीजिए कि अभी हमारा शिक्षा शास्त्री कक्षा के दोनों वर्षों के जो छात्र हैं, प्रथम वर्षीय और द्वितीय वर्षीय, उनके जो कक्षा ले रहे हैं अभी, उनका भी मैं नितिन जी का और डॉक्टर नितिन जी का, डॉक्टर कृष्णकांत जी का मैं हृदय से स्वागत करता हूं, अभिनंदन करता हूं, वंदन करता हूं। हमारे विभाग में इस कार्यक्रम से संलग्न है ये डमरूधर पति जी, रमन कुमार मिश्र जी, दाता राम जी, रजनी विजी जी, गोविंद सरकार जी, कालिका प्रसाद शुक्ल जी, क्षमा कीजिएगा क्योंकि जो सीनियरिटी के हिसाब से आगे पीछे हो जाते हैं, क्षमा कीजिएगा। राकेश वर्मा जी, उन सब का मैं धन्यवाद करता हूं। मैं धन्यवाद करता हूं और अंतिमस्तु पदे पदे जो इस कार्यक्रम के संचालक हैं, और जैसे कि आपको इनकी वाणी से लग रहा होगा कि इनकी वाणी में कितना ओज है और इनके विषय में क्या कहा जाए। ये शिक्षा शास्त्र विभाग है। इस शिक्षा शास्त्र में, इस शिक्षा संकाय में ये हमारे जो अनूप पांडे जी हैं, वो
लोग बाग जो अंग्रेजी वाले कभी कभी कह देते हैं 2 in 1, 3 in 1, लेकिन यदि इनके लिए कहा जाए कि डॉक्टर अनु कुमार पांडे इज ऑल इन वन, तो सहयोग नहीं होगी। मैं इसमें जो इनकी कार्यशालाओं में संचालकत्व है और एवं जो इनके गुणों की विशेषता है, इन सब को ध्यान में रख करके मैं प्रोफेसर सोहनलाल पांडे जी का अभी तो सेवानिवृत्त है, लेकिन फिर भी सेवानिवृत्त होने के बाद भी जो हमारे इस कार्यक्रम में अपना अमूल्य समय दे रहे हैं, हमारे बच्चे को, और न केवल बच्चे को, इसमें हम लोग भी उनसे लाभान्वित होंगे। एक बार फिर मैं आचार्य सोहनलाल पांडे जी का मैं बहुत बहुत स्वागत करते हुए मैं अपनी वाणी को विराम देता हूँ। धन्यवाद सर, आपका भी बहुत बहुत अभिनंदन हमारे अतिथि गणों का स्वागत करने के लिए। इस क्रम में इस कार्यशाला की, द्विदिवसीय कार्यशाला की रूपरेखा बताने के लिए और अन्य प्रस्तावित कहने के लिए मैं आग्रह करूंगा आचार्य श्री गोविंद पांडे जी। आचार्य श्री गोविंद ओम सम्मानीयः अद्यतनीयः अध्यक्षवर्यः अस्माकं निदेशकवर्यः आचार्यः हसझा महोदयः तथा अद्यतनीय विशिष्ट अतिथयः श्रीमन्तः आचार्यः सोहनलाल पांडे वर्यः। आपको सुनाई देगा। ज्येष्ठः आचार्यः श्रीमन्तः नगन्नाथ झा महोदयः, कार्यक्रमस्य संयोजकः आचार्यः नीला तिवारी महोदयः, एवं आचार्यः वरिष्ठ आचार्यः श्रीमन्तः सोमनाथ साहू महोदयः, अशोक कछवा महोदयः, अन्य विभागीय सदस्याः, शिक्षाचार्य प्रथम वर्षीय छात्राः, द्वितीय वर्षीय छात्राः। वस्तुतः यथा शिक्षाचार्य कक्षायाम् आदौ एकवर्षीय पाठ्यक्रम आसीत्, यथा प्रभृति द्विवर्षीय पाठ्यक्रम संजातः, नाम 2014 तः 2014 तः, तस्मात् कालात् आरभ्य द्विवर्षीय पाठ्यक्रमे तत्र प्रायोगिककार्याणां बाहुल्यं जातं, प्रायोगिकविषयाः वर्धिताः। अतः तस्मिन् प्रायोगिककार्ये शैक्षिकोपकरणस्य तथा च संक्षिप्तिकाया विषये शोधलेखन प्रस्तावस्य विषयः प्रायोगिकरूपेण उपस्थापितः। ततः पूर्वं प्रायोगपक्षः तथा स्पष्टतया नासीत्। अतः इदानीं वयं पश्यामः, नाम विगतवर्षेषु प्रतिवर्षं वयं तत्र एतादृशकार्यक्रमः आयोजयामः, कार्यशालाम् आयोजयामः। अस्यां कार्यशालायां ये विशिष्टाः भवन्ति, शिक्षाशास्त्र निपुणाः, शिक्षानुसन्धाने निपुणाः, तेषाम् आह्वानं भवति। तेषां व्याख्यानेन, तेषां मार्गदर्शनेन, तेषां चर्चया, तेषाम् अनुदर्शनेन वयं तत्र कार्यशालायां छात्राणां कृते अपि शोधप्रस्तावलेखनसन्दर्भे तथा च शिक्षणनिर्माणसन्दर्भे वयं छात्रान् बोधयामः। अतः विशेषरूपेण एषा कार्यशाला अस्माकं छात्राणां कृते अस्ति। तत्रापि शिक्षाया छात्राणां कृते ये तावत् तत्र नाम शिक्षानुसन्धान पत्रे तत्रापि उपकरणानां विषये येषां तत्र अनुभवः स्यात्, प्रायोगिकपक्षस्य ज्ञानं स्यात्, विषयस्य ज्ञानं स्यात्, तथा च शोधप्रस्तावः कथं लेखनीयः, शोधप्रस्तावे के अंशाः अपेक्षिताः, तेषां ज्ञानं, शोधप्रस्तावस्य ज्ञानं कथं भवेत् इत्यस्य प्रायोगिकपक्षस्य अत्र विचारः भवति। अनेन माध्यमेन यतोहि तत्र तृतीय सेमेस्टर् मध्ये
शोधप्रस्तावः समर्पणीय छात्रैः समर्पणीयः भवन्ति। अतः तृतीयसत्रे समर्पयिष्यन्ति, चतुर्थसत्रे ते दौसोद्बन्धं लिखिष्यन्ति। अतः छात्राणां कृते तत्र अयं कार्यशाला अपेक्षिता अस्ति इति कृत्वा कार्यशाला आयोजिता। तत्र प्रायोपक्षः अस्ति, अतः उपकरणानां ज्ञानं विषयस्य ज्ञानं भवतु छात्राणां कृते इति। दिनद्वयात्मिका कार्यशाला अस्ति। अत्र प्रातःकाले एकं सत्रं भविष्यति, मध्याह्ने एकं सत्रं भविष्यति, पुनः श्वः अपि प्रातःकाले एकं सत्रं, द्वितीयं सत्रं भविष्यति। नाम तत्र बाह्य विशेषज्ञाः बोधयिष्यन्ति, चर्चां करिष्यन्ति। अन्येषु सत्रेषु तत्र वयं विभागीय अध्यापकाः मिलित्वा चर्चां करिष्यामः। एवं प्रकारेण सामान्यप्रयोगमस्ति इति कृत्वा अहं विरमामि। अधिकं स्वयं न स्वीकरिष्यामि। यत् भारतं यत् संस्कृतम्। अस्तु, धन्यवादः महोदय। इतः अग्रे अस्माभिः वस्तुतः शिक्षाशास्त्रस्य ये धूरिणः सन्ति अस्माकं समेषां कृते आदर्शवत् सर्वदा अस्माकं मार्गदर्शनं कुर्वन्तः भवन्ति। ते अस्माकं गुरवः। अद्यतन कार्यक्रमस्य मुख्यातिथयः आचार्य सोहनलाल पांडे महोदयः। तान् अहं निवेदये मार्गदर्शनेन अस्मान् कृतार्थयन्तु। कृष्णं वन्दे जगद्गुरु। भोपाल परिसरस्य निदेशकवर्यः प्रोफेसर हंसधर झा महोदय, शिक्षा शास्त्र विभागीय सर्वेपि आचार्याः प्राध्यापकाः, शिक्षाचार्यस्य छात्राः। मम विषयः अस्ति शैक्षिकानुसन्धाने शोध प्रस्तावस्य निर्माणम्। अहम् अस्मिन् सन्दर्भे पूर्वं सैद्धान्तिक पक्षस्य किमपि निरूपणं कर्तुम् इच्छामि। शैक्षिकम् अनुसन्धानं सामाजिक अनुसन्धानस्य अन्तर्गते आगच्छति। सामाजिक विज्ञानेषु यादृशम् अनुसन्धानं प्रचलति तादृशम् अनुसन्धानं शिक्षाशास्त्रेऽपि क्रियते। सामाजिक विज्ञानानि कानि कानि? समाजशास्त्रं, सामाजिक विज्ञानं, मनोविज्ञानं, राजनीतिशास्त्रं, नागरिकशास्त्रम्, इतिहासं, भूगोलं सामाजिक विज्ञानस्य अन्तर्गते आगच्छन्ति। अर्थात समाज संबंधितानि विज्ञानानि, समाज विज्ञानानि, सामाजिक विज्ञानानि, शिक्षाशास्त्रमपि सामाजिक विज्ञानस्य अन्तर्गते आगच्छन्ति। यतोहि बालकः, विद्यालयः, शिक्षकः, पाठ्यचर्या, शिक्षणप्रणाल्यः समाजेन एव सम्बन्धिताः सन्ति। पठनं पाठनमपि समाजस्य क्रियाकलापः वर्तते। अनेन अस्य शिक्षाशास्त्रस्य गणना सामाजिक विज्ञानस्य अन्तर्गते भवति। छात्राः अवगच्छन्तु। शिक्षायाम् अनुसन्धानं, शिक्षा संबन्धितम् अनुसन्धानं, शैक्षिक परिस्थित्याम् अनुसन्धानम् अथवा शिक्षाया सर्वेषु क्षेत्रेषु अनुसन्धानं शैक्षिकम् अनुसन्धानं भवति। अस्य अनुसन्धानस्य क्षेत्रम् अतीव व्यापकम्। केवलं शिक्षण संबंधितम् अनुसन्धानं शैक्षिकम् अनुसन्धानं नास्ति। शिक्षा संबंधितेषु क्षेत्रेषु यथा शिक्षाया संबन्धः बालकेन भवति, अध्यापकेन भवति, शिक्षण प्रणाल्याः सह भवति, विद्यालयेन सह अस्ति, पाठ्यक्रमेण सह अस्ति, पाठ्यसहगामी क्रिया भी वर्तते, विद्यालयस्य वातावरणेन सह अस्ति, अभिभावकेन सह अस्ति। ते सर्वेपि समुदायेन संबन्धिताः, समाजेन संबन्धिताः सन्ति। अतः शिक्षा
अथवा शैक्षिक अनुसंधानस्य सम्बन्धः समाजेन वर्तते। एकं कारकम् अन्य कारकं प्रभावयति, अतः विविधेऽपि पक्षेभ्यः अस्य सम्बन्धः वर्तते। सर्वे शृण्वन्ति समीचीनतया? 20 मिनिट सर्वे शृण्वन्ति न? आम श्रूयते आम महोदय 5 मिनिट हो गया आपका। धन्यवादः। शैक्षिक अनुसंधानस्य काले अवलोकयन्तु यत् यदा शैक्षिक परिस्थित्यां कस्याचित् समस्यायाः उत्पत्ति भवति तदा तस्या समस्यायाः विषये वैज्ञानिकं चिन्तनं, वैज्ञानिकरीत्या च समस्या समाधानस्य प्रयासः शैक्षिकम् अनुसंधानं भवति। वैज्ञानिक प्रणाल्यां शोधकर्ता आगमन निगमन इत्यनयोः द्वयोः प्रयोगं करोति। महोदय आम् स्वरूपं सम्यक् न दृश्यते, कैमरा ठीक कर थोड़ा, पूरा चेहरा नहीं आ रहा है। अधुना अभी आओ थोड़ा सा। हाँ, इदानीं सम्यक्। हाँ, धन्यवाद। वैज्ञानिक प्रणाल्यां शोधकर्ता आगमन निगमनस्य प्रयोगं करोति, स विमर्शात्मकं चिन्तनं रिफ्लेक्टिंग थिंकिंग स्वीकरोति, स हाउ आई थिंक और हाउ वी थिंक इत्यस्य विश्लेषणं करोति। कथं वैज्ञानिक विधे शोधकार्यस्य शोध प्रक्रियाया विधे वैज्ञानिक विधि भवति, तस्या वैज्ञानिक विधे कतिपयानि पदानि भवन्ति। प्रथमं पदं भवति समस्याया काठिन्यस्य वा अनुभूति। अस्य अंतर्गते एकां कथां लघुकथां श्रावयामि। एकस्मिन् ग्रामे देवदत्त नामाख्यः कश्चित् जनः निवसति स्म। तस्य परिवारे 5 सदस्याः आसन्। छात्रावधानेन शृण्वन्तु। तस्य परिवारे 5 सदस्याः आसन्। भार्या आसीत्, 3 पुत्रा, 1 पुत्री च। पुत्रपुत्रादयः नगरे पठन्ति स्म। ते तत्रैव निवसन्ति स्म। पठनाय ते नगरे निवसन्ति स्म। ते यदा कदा अवकाशे आगच्छन्ति स्म गृहे। एकदा पत्नी तस्य भार्या 5 दिनाय स्वमातुगृहे अगच्छत्। अपरे दिवसे देवदत्तोऽपि कार्यवशात् अन्यस्मिन् ग्रामे अगच्छत्। स सम्यक् यदा गच्छति स्म तदा स सम्यक्तया प्रवेशद्वारम् आवृतं करोति। लॉक, ताला जिसको कहते हैं हिंदी में, लॉक पिधानम् अपि करोति, समीचीनतया अवलोकयति च। स पुनः पुनः मया सम्यक्तया लोककृतम् इति यदा सः प्रत्यावर्तति अपरेस्मिन् दिवसे यदा अथवा सायंकाले, तदा किम् अवलोकयति? सः अवलोकयति यत् द्वारम् अनावृतम्। द्वारम् अनावृतम् अस्ति, द्वारे लॉक अपि नास्ति। सः चिन्तितः भवति, गृहे कः अस्ति? अहं तु सम्यक्तया द्वारं तिरोहितं, द्वारं पिधानं, द्वारम् आवृतं मया कृतं, तदा अधुना कथं? किम् अस्ति? गृहे कः अस्ति? किं मे भार्या आगता? नहीं, सा कथम आगमिष्यति? तु 5 दिवसाय स मम श्वशुरालये गते, सा तु 5 दिवसाय मम श्वशुरालये गतवती, सा कथम आगमिष्यति? मे सन्तति आगता किल? मे पुत्रः आगता अथवा मे पुत्री आगता? नहीं, ते तु अध्ययने व्यस्ताः। यदा द्वारं केन उद्घाटितं? तदा द्वारं केन उद्घाटितं? किं चोराः आगता?
किम मम गृहे चौर्यम अभवत् स्यात् अंतः कोऽपि अस्ति अनेन कारणेन सः समस्याग्रस्तः भवति देवदत्तः। अंतः प्रवेशं यदि करिष्यामि तदा चोराः मां ताडयिष्यन्ति। किं करोमि यदि चोराः सन्ति? सः अप्रत्याशित घटनायाः समाधानाय प्रयतते। कल्पना कुर्वन्तु सः किं करिष्यति? तस्य मनसि किं भविष्यति? देवदत्तस्य मनसि किम् आगमिष्यति? सः कथं प्रयतिष्यति? कल्पनां कुर्वन्तु। सः एकं सुदृढं काष्ठदण्डं स्वीकरोति, अन्तः प्रविष्टुं वाञ्छति, अन्यान् परिवेशिजनान् आकारयति। संभावना यदि अन्ते चोरा न सन्ति, मामकाः सन्ति, मम परिवार सदस्याः। मामका पांडवाश्च किं कुर्वत संजय? यदि अन्ते मामकाः सन्ति तदा अयं दण्डः, अस्य दण्डस्य को लाभः? शिक्षायाम् अपि तथैव समस्या आगच्छति। यथा देवदत्तस्य पार्श्वे एका समस्या उद्भूता अभवत्। का समस्या? अन्ते कः अस्ति? मया द्वारम् आवृतं समीचीनतया कृतम्, अधुना द्वारम् उद्घाटितम्, अन्ते कः अस्ति? गृहे कः अस्ति इति समस्या तस्य समक्षे आगच्छति। तासु शोधकर्ता तथैव शिक्षायामपि समस्या आगच्छन्ति। तासु समस्यासु शोधकर्ता काठिन्यस्य अनुभवं करोति। अस्माकं शिक्षणकाले, अस्माकं विद्यालयकाले वयं अवलोकयामः। विद्यालयेषु, विद्यालय वातावरणे, अन्यत्र शिक्षा संबंधिता समस्या अनेनेव प्रकारेण आगच्छन्ति। समस्या च विभिन्ना भवन्ति। यथा जीवनस्य इयं समस्या तथैव शिक्षायाः समस्या विभिन्नाः भवन्ति। समस्याया काठिन्यस्य अनुभूत्यानन्तरं सः किं करोति? यदा शोधकर्ता समस्याया काठिन्यम् अनुभवति तदा सः किं करोति? काठिन्यस्य परिसीमाङ्कनं करोति। समस्या कथं जटिला? मम प्रयत्नः अस्या समस्या पर्यन्तमेव भविष्यति, इदमेव सीमाङ्कनम्। मेरा संबंध इस घर से ही, घर अनावृत है और घर में कोई घुसा हुआ है, तो मेरा संबंध इस समस्या से ही है। ऐसे ही शिक्षा शास्त्र का छात्र जब किसी समस्या को लेकर के अध्ययन करना चाहता है तो वो सोचता है कि मेरा संबंध तो केवल इसी से है, बाकी दुनिया में क्या होता है इससे मुझे कोई मतलब नहीं है। पूर्वाग्रहाणां परित्यागं सः करोति। तो इदमेव सीमाङ्कनम्। तो पूर्वं समस्या या चयनं क्रियते। समस्या कथम् आगच्छति अस्य कथाया माध्यमेन वयं ज्ञातुं शक्नुमः। यथा अन्येषां ग्रहाणि अपि अनावृतानि भवन्ति। अनेन किम्? दूसरे के भी घर खुले हो सकते हैं, उससे मुझे क्या लेना देना? मम गृहं किमर्थम् उद्घाटितं, मम गृहं किमर्थम् अनावृतं वर्तते इति सीमाङ्कनम्। केवलं स्वस्य विषये, स्वगृहस्य विषये किं कारणम् इति सीमाङ्कनम्। सीमाङ्कनानन्तरं समस्या समाधानाय काल्पनिकं समाधानम्। तीसरा वैज्ञानिक चरण है। पहला समस्या की खोज करना, दूसरा हुआ उसका सीमांकन करना कि यहीं तक मेरी पहुंच है। तृतीयम सीमांकनानंतरम समस्याया समाधानाय काल्पनिकं समाधानम्। अहं काष्ठदण्डं स्वीकरिष्यामि, तेन
तेन दण्डेन तं चोरम्, एकः चोरः अस्ति तं चोरं ताडयिष्यामि। अथवा यदि मामकः आगता तेन आकारयामि, यथा पूर्वं कक्षायां स्यात्। पूर्व कथायां किं स्यात् में भार्या आगता, स्यात् में पुत्र पुत्रादयः आगता सन्ति। मम गृहे चौर्यम् अभवत्, चोराः सन्ति अन्ते, मम गृहे अन्ते वा चोराः सन्ति इति काल्पनिकं समाधानम्। तो दण्डेन तान् चोरान् ताडयिष्यामि, अथवा मामकाः सन्ति आकारयामि, ते यदि भविष्यन्ति तो बहिः आगमिष्यन्ति ते। अनुसंधानस्य भाषायाम् इदं काल्पनिकं समाधानं परिकल्पनानां निर्धारणं कथ्यते। कथायाम् अवलोकयन्तु, तथैव समस्याया अंतर्गते, एकस्य समस्याया अंतर्गते काल्पनिकं समाधानं सः वाञ्छति, सः करोति। परिकल्पना च पॉजिटिव। मामकः समागता, मम भार्या समागता, मम पुत्री समागता, मम पुत्रः आगता किल, काल्पनिकं समाधानं पॉजिटिव। नेगेटिव, चोरः आगता, नेगेटिव। अथवा नल, न तु चोराः सन्ति, न तु मामकः समागता, मया हि सम्यक्तया आवृतं न करोति इति नल अनेन इत्यनेन रूपेण भवितुम् अर्हति। तदनन्तरं चतुर्थं निगमनात्मक स्तरे समाधानस्य प्रयासः। निगमनात्मक प्रणाल्या विषये वयं सर्वे जानीमः। व्याकरणस्य ये छात्राः सन्ति ते सर्वे जानन्ति निगमनात्मक स्तरे समाधानस्य प्रयासः अथवा तथ्यानां निगमनात्मक स्तरे विवेचनं, निवेदनात्मकं विश्लेषणात्मकम्। अत्र अस्माकं कथायां नायकः देवदत्तः अस्ति। स चिन्तयति द्वारस्य अनावरणस्य कारणम् अस्ति। यदि अन्ते मामकाः सन्ति तदा मम ध्वनि श्रवणानन्तरं ते बहिरागमिष्यन्ति। यदि अन्ते चोराः सन्ति तदा दण्डस्य ध्वनिं करिष्यामि, लाठीपीठना, ऐसे चोराः पलायिताः भविष्यन्ति। कश्चित् आगतः अथवा अस्य मालिक, अस्य भवनस्य मालिक आगतवान्, ते पलायिताः भविष्यन्ति। पंचमं क्रियात्मक स्तरे परिकल्पनानां परीक्षणम्। क्रियात्मक स्तरे परिकल्पनानां परीक्षणं तदा कार्यं करोति। सः अन्तः गच्छति, दण्डं स्वीकृत्य अन्तः गच्छति, अथवा वयं शोधार्थिनः तथ्यानां विश्लेषणात्मकं कार्यं कुर्मः। क्रियात्मक स्तरे परिकल्पनानां परीक्षणम् अर्थात् तथ्यानां संकलनस्य विश्लेषणस्य च आधारेण या परिकल्पना तस्य मनसि आसन् तासां सर्वासां परीक्षणं करोति। अस्माकं कथायां पत्नीम् आकारयति, एकं समाधानम् अस्ति, पत्नीम् आकारयति। अरे भगवान में आ गया, यदि प्रत्युत्तरं मिलति तदा समाधानम् अपि मिलति। यदि नैव मिलति तदा अरे राजू, अरे दिनेश, अरे गोपाल, अरे अनीता, तुम आ गए तुम लोग। यदि बहिरागच्छन्ति ते सर्वे तदा समाधानं मिलति, नागच्छन्ति तदा समाधानं पॉजिटिव इत्यस्य अवस्थायां, नेगेटिव इत्यस्य अवस्थायां नागच्छन्ति अस्माकं परिकल्पना निरस्ता। तथैव चौराणां विषये तेऽपि अन्तः सन्ति अथवा लुण्ठनं कृत्वा पलायिता, न जाने स दण्डध्वनिं करोति। तो परिकल्पनानां परीक्षणम् इति
पंचमं सोपानं। षष्ठं सोपानम् अस्ति निष्कर्षस्य निष्कासनम्। या परिकल्पना स्वीकृता तासाम् आधारेण परिकल्पनानां स्वीकृते आधारेण निष्कर्षस्य निष्कासनं करोति। हाय मैं लुट गया, अरे वाह मेरी पत्नी आ गई, अद्यम में संततिरागता, मैं बच गया, चोरों ने नहीं लूटा। शिक्षिकानुसंधानेपि अनेनैव प्रकारेण कार्यं क्रियते। शिक्षिकानुसंधानं प्रायः त्रिधा क्रियते, बहुविधं भवति। अहं केवलं छात्राणां विषये ज्ञापयामि, प्रायः छात्राः त्रिधा कुर्वन्ति शिक्षकम् अनुसन्धानम्। ये छात्राः सांख्यिक्या प्रयोगे असमर्थाः भवन्ति, ते प्रायः एकां परिस्थितिम्, एकं सन्दर्भम्, एकाधिकं वा पुस्तकं स्वीकृत्य, एकं लेखकं स्वीकृत्य तत्र शैक्षिकतत्त्वादीनां विवरणं प्रस्तुवन्ति। तादृशम् अनुसन्धानम् ऐतिहासिकं विवरणात्मकम् अनुसन्धानं कथ्यते। केचन संस्कृतस्य मार्गदर्शकाः, संस्कृतस्य छात्राः एतादृशम् अनुसन्धानं स्वीकुर्वन्ति। मम पार्श्वे बहवः शोधप्रबन्धाः आगच्छन्ति। प्रायः पुरातनविद्वांसः ये भवन्ति, तेषां छात्राणाम् अनुसन्धानानि एतादृशानि एव भवन्ति। एतादृशे अनुसन्धाने पुस्तकादीनाम् ऐतिहासिकविवरणादीनां पठनं कृत्वा निष्कर्षस्य निष्कासनं क्रियते, किन्तु अध्ययनं वैज्ञानिकम् एव भवति। सर्वत्र वैज्ञानिकम् अध्ययनं भवति। द्वितीयः प्रकारः अस्ति सर्वेक्षणात्मकम् अनुसन्धानम्। एतादृशे अनुसन्धाने एकं समुचितं मानकीकृतम् उपकरणं स्वीकृत्य, एकम् अधिकानि उपकरणानि वा उपकरणानि स्वीकृत्य निश्चितजनसंख्याया न्यादर्शे सर्वेक्षणं क्रियते। प्राप्ततथ्यानां विश्लेषणस्य आधारेण निष्कर्षस्य निष्कासनं क्रियते। इदं वैज्ञानिकम् अनुसन्धानं भवति। शैक्षिकानुसन्धाने, मनोवैज्ञानिकानुसन्धाने इदम् अनुसन्धानं प्रायेण प्रचलति। अस्मिन् अनुसन्धाने तुलनाया आधारेण, सहसम्बन्धस्य आधारेण वा पृथक्ताया च अवज्ञानं क्रियते। तुलना, सहसंबंध, समीक्षा, सर्वेक्षण, ये सब मानकीकृतस्य उपकरणस्य अभावे, प्रायः मानकीकृतस्य उपकरणस्य आवश्यकता भवति एतादृशे अनुसन्धाने। किन्तु मानकीकृतस्य उपकरणस्य अभावे बहवः शोधार्थिनः स्वस्य उपकरणस्य निर्माणम् अपि कुर्वन्ति। उपकरणस्य मानकीकरणस्य ये विधयः भवन्ति, तेषां परिपालनं कुर्वन्ति। किन्तु संस्कृतस्य छात्राः प्रश्नावल्या प्रायः अमानकीकृतस्य प्रश्नावल्या प्रयोगम् आचरन्ति। तेषां पार्श्वे मानकीकृतम् उपकरणं नैव भवति। ते मानकीकरणं कथं क्रियते तं न जानन्ति। अतः ते अमानकीकृतस्य उपकरणस्य प्रयोगं कुर्वन्ति। बहु अनेकेषु स्थानेषु किं क्रियते, 5 जनानां विदुषां पार्श्वे प्रश्नावली समीक्षाया कृते ते प्रेषयन्ति छात्राः एतादृशा। किन्तु तेन मानकीकरणं न भवति। मानकीकरणस्य बहूनि सोपानानि भवन्ति। तेन यथा वयं जानीमः, कोविड इत्यस्य वेक्सीन् इत्यस्य मानकीकरणम् अभवत्, तस्य मानकीकरणस्य कृते अनेकानि अनुसन्धानानि अभवन्। तथैव
परीक्षणस्य मानकीकरणं क्रियते तस्य कृते अनेकानि अनुसंधानानि भवन्ति, बहवः प्रयोगाः भवन्ति, तदनन्तरं मानकी अस्य बहवः प्रणाल्यः सन्ति। टेस्ट रीटेस्ट मेथड, अर्धविच्छेदन स्प्लिट हाफ मेथड इत्यादयः बहवः। फिर उसके बाद में वैधता, विश्वसनीयता सब ज्ञात करना है, तब जाकर के मानकीकृत उपकरण तैयार होता है जिसकी वैधता होती है, विश्वसनीयता होती है। प्रायः संस्कृतस्य छात्राः प्रश्नावल्या अमानकीकृतस्य प्रश्नावल्या प्रयोगम् आचरन्ति तदा समीचीनम्। तृतीय प्रयुक्त प्रकारः भवति प्रयोगात्मक अनुसन्धानम्। प्रयुक्त प्रकारः अस्मिन् प्रथमतया प्रयोगस्य आधारेण निष्कर्षस्य निष्कासनं क्रियते। उदाहरणतया समानवर्गीयाणां छात्राणां चयनं क्रियते, तस्य वर्गस्य समानभागे विभाजनं क्रियते। एते छात्राः अस्यां कक्षायां भविष्यन्ति, एते छात्राः अस्यां कक्षायां भवति। एकः अन्यस्य प्रकारेण, एकः छात्रः अन्यस्य प्रकारेण प्रयोगं कुर्वन्ति, अपरस्य वर्गस्य छात्रा अन्येन प्रकारेण, उभयोः वर्गयोः तुलना क्रियते। प्रयोगात्मक विधे तथा परिचलति। एकः भागः सूत्र, उदाहरणम्, एकः भागः व्याकरणं सूत्रविधि माध्यमेन पाठ्यते, अपरः भागः विश्लेषण संश्लेषण विधि माध्यमेन व्याकरणस्य पाठं पठति। कस्य विधेः प्रभावः अधिकः? व्याकरण सूत्र विधेः प्रभावः अधिकः भवति, विश्लेषण संश्लेषण विधेः प्रभावः अधिकः भवति। अस्य प्राप्ताङ्कः अस्य प्राप्ताङ्कः, उभयोः प्राप्ताङ्कयोः तुलना। प्रयोग विधि वयम् अवगताः, सर्वे छात्राः वयम् अवगताः यत् शैक्षिकम् अनुसन्धानं बिन्दवः अवगताः। बिन्दवः के सन्ति? शैक्षिकम् अनुसन्धानं सामाजिक अनुसन्धानेषु आगच्छति इति वयम् अवगताः। द्वितीयमस्ति सामाजिक विज्ञानेषु वैज्ञानिक विधेः प्रयोगः भवति। केवलं विज्ञानेषु, प्राकृतिक विज्ञानेषु, भौतिक विज्ञानेषु एव वैज्ञानिक विधेः परिपालनं न भवति। सामाजिक विज्ञानेषु, शिक्षाशास्त्रं सामाजिक विज्ञानम् अस्ति, अतः शिक्षाशास्त्रेऽपि सामाजिक विज्ञान विधेः प्रयोगः भवति। इदं शिक्षाशास्त्रं भाषाशास्त्रं नास्ति, अतः भाषाशास्त्रस्य दृष्ट्या, भाषा विज्ञानस्य दृष्ट्या अध्ययनं नैव भवति, नैव कर्तुं वयं पारयामः। वयं सामाजिक विज्ञानस्य दृष्ट्या एव शिक्षाशास्त्रस्य भाषा संबन्धितमपि वैज्ञानिक दृष्ट्या अध्ययनं कुर्मः। वैज्ञानिक विधेः परिपालनं शैक्षिक अनुसन्धाने निश्चयेन भवेत् इति। शैक्षिक प्रणाल्याः चरणाः, वैज्ञानिक प्रणाल्याः चरणाः भवन्ति। वैज्ञानिक प्रणाल्याः सोपानानि भवन्ति। तेषां क्रमशः परिपालनस्य आवश्यकता अस्माभिः अवलोकिता। सर्वे चरणाः अस्माभिः अवलोकिताः। समस्यायाः प्रादुर्भावः, समस्यायाः उत्पत्ति, समस्या तदा प्रवृत्ति अंतपर्यन्तं निष्कर्ष निष्कासनम् अनेन प्रकारेण क्रमशः परिपालनं भवति। अन्तिमः क्रमः प्रथमेनागच्छति, प्रथमः क्रमः मध्येनागच्छति, मध्यक्रमः अन्तेनागच्छति, मध्यक्रमः प्रथमेनागच्छति। क्रमशः परिपालनं भवति। यदा भवन्तः अवलोकयन्ति यत् कश्चित् तैल विक्रेता तेल
यंत्र मध्ये यत्र तेल निष्काशनम सः पूर्वं किं करोति? तिलान स्वीकरोति। तिल स्वीकृत करता है, पहले वो तिल लेता है कि पहले वो तेल लेगा, तिल लेगा। तिलान स्वीकरोति, तिलान तस्य मशीन मध्ये सः प्रेषयति। तदनंतरम खल, जिसको कहते हैं खल या वेस्ट, एकतः गच्छति, तैलम एकतः गच्छति। उत्पादनं किमस्ति? तैलम्। उत्पादनम् अस्माकं शोधे किमस्ति? निष्कर्षः। वैज्ञानिकचरणेषु प्रथम चरणं भवति समस्याया अनुभूति, समस्याया प्रादुर्भावः। द्वितीयः समस्या समाधानस्य कृते शोधकर्ता कतिपयानां परिकल्पनानां निर्माणं करोति। सः निगमनात्मक रूपेण समाधाने विचारं करोति। तथ्यानाम् आधारेण परिकल्पनानां परीक्षणं करोति। अंततः निष्कर्षे गच्छति। प्रायः शिक्षिकानुसंधाने छात्रा ऐतिहासिकं, विवरणात्मकं, सर्वेक्षणात्मकं, प्रयोगात्मकं च अनुसंधानं कुर्वन्ति। सर्वेक्षणात्मक अनुसंधाने मानकीकृतानां परीक्षणानां प्रयोगः भवति, अथवा अनुसंधाता स्वनिर्मितस्य मानकीकृत परीक्षणस्य मानकीकरणं करोति। साम्प्रतं शोधप्रस्तावस्य आलेखनं कथं क्रियते? शोधप्रस्तावस्य आलेखने सर्वप्रथमं ये छात्राः उपस्थिताः सन्ति ते यदि लेखने समर्था, तेषां पार्श्वे लेखनी अस्ति, पत्रम् अस्ति, ते लेखनं कुर्वन्तु। सर्वप्रथमं समस्याया निर्धारणं क्रियते। समस्या प्रादुर्भूता भवति, समस्याया प्रादुर्भावः भवति, समस्याया अनुभूतिः भवति, समस्या या आगमनं भवति, तदेव समस्या, तदेव अनुसंधानं भवति। समस्या नागच्छति कि किसने दिया तुमको टॉपिक? गुरुजी ने दिया। तुम क्या अनुसंधान करोगे? गुरुजी ने दिया तो तुम्हारे अंदर, तुम्हारे दिमाग में कुछ समस्या पैदा हुई, कहीं पढ़ने पढ़ाने में, स्कूल में, कहीं किसी वातावरण में, किसी परिस्थिति में, तो उसका अनुभव करो ना, वहां से बात करो। तो सर्वप्रथम समस्याया निर्धारणं क्रियते। इयं समस्या किमर्थमस्ति? शिक्षाशास्त्रस्य समस्या किमर्थमस्ति? शिक्षाया समस्या किमर्थमस्ति? समस्या च अनुसंधानस्य प्रारूपस्य अथवा अनुसंधान प्रस्तावस्य, शोध प्रस्तावस्य उपरि भागे, उपरि समस्या कुत्र लिखिता भवति? उपरि शोध प्रस्तावस्य आलेखनं, लेखनं यदा क्रियते, निर्माणं यदा क्रियते तो उपरि भागे, न तु मध्यभागे, उपरि भागे समस्याया लेखनं क्रियते। स्थूलाक्षरेषु, मोटे अक्षरों में, टंकिता मुद्रिता वा भवति, तस्या मुद्रणं, समस्याया मुद्रणं, टंकणं वा मोटे शब्दों में, स्थूलाक्षरेषु। समस्याया सीमांकनं क्रियते। यदा समस्या निर्धारिता भवति तदा तस्य समस्याया सीमांकनं क्रियते। ये अध्यापकाः भवन्ति ते शोध प्रस्तावस्य अंतर्गते शोधरूपरेखायां यदा न्यादर्शस्य लेखनं कुर्वन्ति तदा सीमांकनं लिखन्ति। तत् न्यादर्शस्य सीमांकनम् अस्ति।
शोध समस्याया सीमांकनम शोध समस्यायामेव क्रियते। शोध समस्याया सीमांकनम शीर्षके। शीर्षक शब्दः अस्माकं शिक्षाशास्त्रे नैव स्वीक्रियते। वयं प्रायः शोध समस्या इति कथयामः। अर्थात समस्या सार्वभौमिक समस्या न भवेत्। सार्वभौमिक कश्चित् अध्यापकः आसीत् अस्माकं जीवने एव, अस्माकं परिसरेषु एव एकः अध्यापकः आसीत्। सः अध्यापकः छात्राय एका समस्या कार्याय दत्तवान्। समस्या सार्वभौमिकी आसीत्। उदाहरणं ददामि। सा समस्या नासीत्, उदाहरणं केवलं प्रस्तौमि। संस्कृत छात्रेषु व्यवहार कुशलता। इयं समस्या सार्वभौमिक समस्या। अस्या समस्याया विस्तारः समग्रे भारते, नेपाल देशे, पाश्चात्य देशेषु समग्रे विश्वे अस्ति। संस्कृतं ये पठन्ति ते सर्वे किं सर्वेषाम् अध्ययनं वयं कर्तुं पारयामः। नेपाल देशेपि त्रिभुवन विश्वविद्यालये संस्कृतस्य अध्यापनं प्रचलति। तेषाम् अध्ययनं वयं कुर्मः। रूस देशेपि संस्कृतं पाठ्यते, जापान देशेपि पाठ्यते, अमेरिका देशेपि पाठ्यते, इंग्लैंड देशेपि पाठ्यते। सार्वभौमिक समस्या अस्ति। तथा न स्यात्। यत्र तत्र संस्कृतस्य छात्राः पठन्ति तत्र पर्यन्तं व्यापकम् अस्ति। अनेन इयं सार्वभौमिक समस्या अस्ति। भारतपर्यन्तमपि विशालं क्षेत्रं नै। भारते संस्कृतस्य छात्रेषु कश्चित् लिखति यदि भारते संस्कृतस्य छात्रेषु किम् अस्माकं व्यवहार कुशलता। भारतमपि व्यापकं, भारतस्य क्षेत्रमपि व्यापकं विशालं क्षेत्रं, राज्यपर्यन्तमपि विशालं क्षेत्रं। किं वयं कर्तुं पारयामः राज्यपर्यन्तस्य? यत् अस्माकं न्यायादर्शः चितः न्यायादर्शः सर्वे राज्यस्य प्रत्येकं क्षेत्रस्य प्रतिनिधित्वं करोति किं? नहीं। विद्यालयस्य छात्राः, महाविद्यालयस्य छात्राः, पाठशालानां छात्राः, कीदृशाः छात्राः? संस्कृतस्य छात्राः। कौन से छात्र? संस्कृत के छात्र स्कूल में भी संस्कृत पढ़ाई जाती है, कॉलेज में भी पढ़ाई जाती है, विश्वविद्यालय में भी पढ़ाई जाती है। क्या कौन से छात्रों का अध्ययन करना चाहते हैं? तो ऐसी चीजें नहीं लेना है। व्यापक स्तर जिसका हो वो नहीं चुनना है। अतः शीर्षके अर्थात समस्यायामेव सीमांकनं भवेत्। यथा सीमांकनस्य प्रयासः कश्चित् अस्ति। मध्य प्रदेश राज्ये अधिस्नातक स्तरे अध्ययनरतेषु छात्रेषु व्यवहार कुशलताया अध्ययनं। कश्चित् छात्रः चयनम् अकरोत्। मध्य प्रदेश राज्ये अधिस्नातक स्तरे अध्ययनरतेषु छात्रेषु सर्वं समीचीनमस्ति अत्र, किन्तु मध्य प्रदेश राज्यं व्यापकं राज्यमस्ति। अधिस्नातक स्तरीयाः छात्राः तत्र सागर विश्वविद्यालयेपि, जबलपुर विश्वविद्यालयेपि, भोपाल विश्वविद्यालयेपि, बरकतुल्लाह विश्वविद्यालयेपि, अहिल्या विश्वविद्यालय, उज्जैन विश्वविद्यालयेपि, अन्यत्र सर्वत्र तेषां महाविद्यालयाः, बहवः महाविद्यालयाः तत्र। केषां सर्वे गमिष्यन्ति, सर्वत्र गमिष्यामः किल? नहीं। तदा अत्र अवलोकयन्तु, यत्र मध्यप्रदेश राज्यमपि विशालं, तत्र स्नातकस्तरीयाः महाविद्यालयाः, विश्वविद्यालयाः अपि असीमिताः। किम् अस्माकं दत्तसङ्कलं प्रत्येकं
विश्वविद्यालये प्रत्येकं महाविद्यालये भविष्यति। We will collect data from all universities and all colleges. No. तदा सीमांकनं समस्यायामेव भवति। तदा कथं सीमांकनं कर्तुं शक्नुमः? मालवा क्षेत्रस्य, बुन्देलखण्ड क्षेत्रस्य अथवा अन्यस्य क्षेत्रस्य समस्यायां समावेशः स्यात्। केवलं मालवा क्षेत्रस्य, मालवा क्षेत्रं सीमितं। 5 महाविद्यालयाः, 10 महाविद्यालयाः, 15 महाविद्यालयाः, सीमिताः विश्वविद्यालयाः। अनेन प्रकारेण सीमाङ्कनं करणीयं समस्यायां। छात्राः कीदृशाः सन्ति? विद्यालयस्तरीया छात्रा तदं सीमितं, जनपदस्तरीय सीमाङ्कनं स्यात्। विद्यालयस्य छात्राः मिडिल स्तरीय छात्राः तदा जनपद स्तरीय सीमाङ्कनम्। माध्यमिक स्तरीय छात्राः तदापि जनपदीय स्तरीय सीमाङ्कनम् अथवा मंडल स्तरीय सीमाङ्कनम्। अनेन प्रकारेण सीमाङ्कनं स्यात्। यादर्शे चिताः जनाः तस्य क्षेत्रस्य जनसंख्यायाः प्रतिनिधित्वं कुर्वन्ति। उस क्षेत्र की जनसंख्या का प्रतिनिधित्व करें। वयं पुस्तकस्य लेखनं नैव कर्तुम् इच्छामः। पुस्तके शीर्षकं संक्षिप्तं भवति, किन्तु प्रबन्धे, शोध प्रबन्धे शीर्षकं विस्तृतं, बोधगम्यं, किन्तु स्पष्टं भवति। अनेन चिन्ता मास्तु। यदि विस्तृतम् अपि शीर्षकं भवति, 3 पङ्क्तिषु पङ्क्तिद्वये शीर्षकं भवति, सीमाङ्कनं करोतु। छोटा करो, ये तो बहुत बड़ा लग रहा है। समझे नहीं भाई। समझना है तो उसको विस्तार देना, स्पष्ट करना होगा। जो स्पष्ट करेगा, जिसको पढ़ते ही, शीर्षक को पढ़ते ही अंदर क्या किया है ये पता चल जाए, वही शीर्षक है। पंक्तिद्वये पंक्तित्रयेव कर्तुं शक्यते। ये किताब नहीं लिख रहे हैं, मैंने पहले कहा ना, वयं पुस्तकस्य लेखनं नैव कुर्मः, वयं शोध प्रबन्धस्य लेखनं कर्तुम् इच्छामः। तदा शीर्षकम् असीमितं, विस्तृतम् अपि भवितुम् अर्हति। पठनेन अन्ते किमस्ति? अन्तः, पुस्तकस्य अन्तः किमस्ति तस्य ज्ञानं शीर्षकेनैव भवेदिति। द्वितीयं कार्यम् अस्ति समस्याया पूर्वं मुखपृष्ठस्य विवरणं प्रस्तौमि। शीर्षकस्य लेखनानन्तरे शीर्षकस्य अधोभागे उपाधिनां यस्य कृते शोध प्रबन्धस्य समर्पणं भविष्यति तस्य उपाधेः तत् लेखनं क्रियते। अथवा यथा शिक्षाचार्ये कक्षाया आंशिक प्रतिपूर्तये लघुशोध प्रबन्धः प्रस्तुतः, लघुशोध प्रबन्धः प्रस्तुतोऽयं लघुशोध प्रबन्धः। आंशिक प्रतिपूर्तया शिक्षाशास्त्री कक्षायाम् आंशिक अयं भागः, शोध प्रबन्धस्य भागः आंशिक प्रतिपूर्तया। किन्तु विद्यावारिधि उपाधयः प्रस्तुतोऽयं शोध प्रबन्धः, तत्र लघुशोध प्रबन्धः, अत्र शोध प्रबन्धः। तस्य कस्य विश्वविद्यालयस्य इदं विश्वविद्यालयस्य नामपूर्वकं लेखनं क्रियते। उपरि किं समस्या, तदनन्तरं विश्वविद्यालयस्य नामपूर्वकम्, उपाधेः नामपूर्वकं, शोध प्रबन्धस्य पूर्ति। तदनन्तरं बहुषु स्थानेषु केवलं शोधकर्तुः परिचयः दीयते।
शोध मार्गदर्शकस्य परिचयः नैव दीयते। यदा मया यदा शोधकार्यं विहितं तदा केवलम् उपरि पृष्ठे मम नामेव आसीत्। जामिया मिलिया इस्लामिया विश्वविद्यालये तत्र शोध कर्तुः परिचयः केवलं दीयते स्म। मार्गदर्शकस्य विवरणं आन्तरिकपृष्ठे भवति स्म। निम्नभागे विभागीय वर्णनं, विभागस्य वर्णनं, कस्य विभागस्य शोधकार्यमिदम् अस्ति। इदम् अस्माकं विश्वविद्यालये परंपरा वर्तते। एकतः मार्गदर्शकस्य नाम, एकतः शोध कर्ता यः अस्ति तस्य नाम। तो शोध मार्गदर्शकः कः अस्ति, आचार्यः, तदा तस्य नाम, शोध कर्तुः परिचयः तस्य नाम। निम्न मध्यभागे अन्तिमे निम्नतमे भागे विभागस्य नाम, विश्वविद्यालयस्य विवरणस्य काले मध्ये विद्यालयस्य प्रतीकचिह्नम् अपि दीयते। द्वितीयं कार्यमस्ति समस्यायाः भूमिका। आन्तरिकपृष्ठे सर्वप्रथम भूमिकायाः लेखनं क्रियते। तो भूमिका, इयं समस्या कथमस्ति, भूमिकायां किं लिखितं भवति, रूपरेखायां किं लिख्यते, अन्यं विवरणं न दीयते। इयं समस्या कथम् अस्ति, शोध समस्या कथम्, इयं समस्या शैक्षिक शोध समस्या कथम् अस्ति, इयं समस्या महत्वपूर्ण समस्या कथम् अस्ति, इयं समस्या समाधान योग्या समस्या कथम् अस्ति, इत्येषां सर्वेषां प्रश्नानां समाधानम् अस्यां भूमिकायां दीयते। तदनन्तरं स्पष्टरूपेण समस्यायाः लेखनं क्रियते। सम्यक्तया समस्यायाः लेखनं भूमिकायाम् एव क्रियते। उपोद्घातः अन्येन प्रकारेण अपि अस्य लेखनं क्रियते। समस्यायां प्रत्येकं पदस्य, प्रत्येकं पक्षस्य व्याख्या अपि क्रियते। समस्या लेखनानन्तरे प्रत्येकं पदस्य, समस्यायां ये पदा, यदा अस्माकं मालवा क्षेत्रस्य, तो मालवा क्षेत्रस्य के जनपदाः सन्ति तेषां परिचयः, मालवा क्षेत्रं किम् अस्ति, अधिस्नातकस्तरः किम् अस्ति, ये MA आचार्य स्तरे पठन्ति ते अधिस्नातकस्तरीया छात्रा अथवा अस्य समीचीनं विवरणं अन्यमस्ति। तेषु छात्रेषु किमस्ति, तेषां छात्रेषु यस्या योग्यतायाः मापनं वयं कर्तुम् इच्छामः तस्या योग्यतायाः विवरणम्। अग्रिमम् अस्ति अध्ययनस्य उद्देश्यानां निर्धारणम्। तदनन्तरं प्रारूपे, शोध प्रारूपे, शोध प्रस्तावे समस्यायाः विषये, कार्यस्य च विषये उद्देश्यानां निर्धारणं क्रियते। यतो हि वैज्ञानिकम् अनुसन्धानम् उद्देश्यानां प्रकाशे सम्पाद्यते। अस्माकं समस्यायां यथा पश्यन्तु, मध्यप्रदेश राज्यस्य मालवा क्षेत्रे अधिस्नातक स्तरे अध्ययनरतानां छात्राणां व्यवहारकुशलतायाः अध्ययनम् इत्यत्र कानि उद्देश्यानि भविष्यन्ति, तेषु प्रमुखोद्देश्यानि एतानि सन्ति, इमानि सन्ति। अधिस्नातकस्तरीयेषु समग्रेषु छात्रेषु व्यवहारकुशलतायाः स्तरस्य ज्ञानं मापनं वा। द्वितीयं महाविद्यालये अध्ययनरतेषु छात्रेषु व्यवहारकुशलतायाः मापनं, विश्वविद्यालयेषु अध्ययनरतेषु अधिस्नातकस्तरीयेषु छात्रेषु व्यवहारकुशलतायाः स्तरस्य ज्ञानं, जनपदस्तरेषु
छात्रेषु व्यवहार कुशलताया ज्ञानम, बालक बालिका भेदेन व्यवहार कुशलताया ज्ञानम। इंदौर उज्जैन नगरियो छात्रेषु व्यवहार कुशलताया ज्ञानम, अन्येषु नगरेषु छात्रेषु व्यवहार कुशलताया ज्ञानम। सर्वेषां छात्राणां व्यवहार कौशलस्य परस्पर तुलना अनेन प्रकारेण तृतीयमस्ति, अग्रिममस्ति जनसंख्या न्यादर्शस्य। पश्यन्तु, जनसंख्या अथवा समष्टि शब्दः किं द्योतयति? अस्माकम् अनुसन्धाने मध्यप्रदेशस्य राज्यस्य मालवा क्षेत्रस्य अधिस्नातक स्तरीया अध्ययनरता छात्राः समष्टि अथवा जनसंख्या सन्ति। समग्र छात्राः मालवा क्षेत्र से अधिस्नातक स्तरे ये छात्राः पठन्ति ते समष्टि अथवा जनसंख्यायाम् आगच्छन्ति। तेषु कतिपयानां छात्राणां चयनं ये जनसंख्याया प्रतिनिधित्वं कुर्वन्ति न्यादर्शः कथ्यते। यदि जनसंख्यायां 2,000 छात्राः सन्ति तदा वयं तेषु 400 अथवा 500 छात्राणां निर्धारितम् अनिर्धारितं वा चयनं कुर्मः, अयं न्यादर्शः कथ्यते। जनसंख्यायां ये छात्राः भवन्ति तेषु यस्य चयनं वयं कुर्मः तच्चयनं, यस्य जनसंख्याया चयनं वयं कुर्मः तच्चयनं न्यादर्शः भवति। न्यादर्शस्य चयनस्य विभिन्न प्रकाराः भवन्ति। तेषु प्रकारेषु कस्यचित् एकस्य प्रकारस्य चयनं क्रियते, न्यादर्शस्य निर्धारणं क्रियते अनेन का। तदनन्तरं प्राक्कल्पना अर्थात् पूर्वकल्पना। यथा अस्माकं कथायां देवदत्तस्य परिकल्पना में गृहिणी आगता, में पुत्रः आगतवान्, में पुत्री आगता, अनेन प्रकारेण चोरः आगता, अनेन प्रकारेण तस्य परिकल्पना आसीत्। तो पूर्वकल्पना शोधकर्ता शोधकार्यस्य संभावित निष्कर्षस्य परिणामस्य विषये संभावितम् आकलनं करोति। इदम् आकलनं पक्षे विपक्षे अथवा तटस्थ रूपेण भवति। परिकल्पना कथ्यते। परिकल्पना च उद्देश्यानुरूपा भवति। परिकल्पना यथा उद्देश्यानि भवन्ति तथैव प्रत्येकम् उद्देश्यम् अनुसृत्य एका परिकल्पनाया निर्माणं क्रियते। यादृशानि उद्देश्यानि भवन्ति तदनुरूपमेव परिकल्पना भवन्ति। अस्माकं समस्यायाम् अधिस्नातक स्तरेषु छात्रेषु विनयशीलता अस्ति, अनेन रूपेण परिकल्पना भवितुम् अर्हति। इंदौर नगरीय छात्रेषु उज्जैन नगरीय छात्राणाम् अपेक्षा विनयशीलतायाः स्तरः न्यूनः अस्ति, अनेन प्रकारेण। तदनन्तरं लिखितं भवति प्रयुक्त शोध प्रविधि। भवन्तः कस्य प्रविधेः आधारेण शोधकार्यं सम्पादयिष्यन्ति इदं समस्यायाः उपरि निर्भरं भवति। यथा समस्या तथैव प्रविधि। यथा समस्या भवति, समस्या ऐतिहासिक विवरणात्मिका भवति, तदा वर्णनात्मक अनुसंधानस्य प्रविधेः आवश्यकता भवति। यदि समस्या सर्वेक्षणात्मिका तदा सर्वेक्षणात्मक विधेः, यदा समस्या प्रयोगात्मिका तदा प्रयोगात्मक प्रविधेः प्रयोगः भवति। तदनन्तरं प्रयुक्तानि उपकरणानि। सर्वेक्षणात्मक प्रविधौ अथवा प्रयोगात्मक प्रविधौ उपकरणानां प्रयोगं क्रियते। उपकरणेषु प्रश्नावली, परीक्षणं, निर्धारणमापिनी रेटिंग स्केल, अवलोकनम ऑब्जर्वेशन, साक्षात्कार इंटरव्यू, अनुसूची,
इन्वेंटरी इत्यादीनां प्रयोगः क्रियते। बहवः विधेयः भवन्ति तेषु एतेषु परीक्षणम् अनुसूची प्रश्नावली निर्धारण मापनी प्रायः मानकीकृतानि उपकरणानि भवन्ति। रेटिंग स्केल, इन्वेंटरी, परीक्षण, क्वेश्चनेयर, ये सब मानकीकृत मिल जाते हैं। नहीं होते हैं तो मानकीकृत बनाने पड़ते हैं। मानकीकृतानि भवन्ति किन्तु अवलोकनम्, निरीक्षणं, साक्षात्कारादयः ये मानकीकृताः नैव भवन्ति। साक्षात्कारः मानकीकृतः नैव भवति। एतानि मानकीकृतानि अमानकीकृतानि उपकरणानि भवन्ति। उत्तम अनुसन्धानस्य कृते मानकीकृतम् उपकरणानां प्रयोगः क्रियते। एतेषाम् उपकरणानां वैधता विश्वसनीयता निर्धारिता भवति। तदनन्तरं प्रयुक्त सांख्यिकीय विधयः, तेषां सांख्यिकीय विधीनां वयं प्रयोगं कर्तुम् इच्छामः। अनुसन्धाने तेषां परिचयः दीयते। उपकरणानां माध्यमेन दत्तसङ्कलनस्य कृते उपकरणानां माध्यमेन दत्तसङ्कलनस्य अनन्तरं तेषां व्यवस्थापनं क्रियते। प्रदत्तानां व्यवस्थापनं क्रियते। व्यवस्थापनानन्तरं सारणीयनं क्रियते। सारणीयनानन्तरं तेषां विश्लेषणं क्रियते। विश्लेषणं च सांख्यिकीय विधीनां क्रियते, माध्यमेन क्रियते। सांख्यिकीय विधयः के मध्यमानं, मीन इत्यस्य माध्यमेन मानक विचलनं, प्रामाणिक त्रुटेः, स्टैंडर्ड एरर, क्रांतिका अनुपातः, क्रिटिकल रेशियो, टी मूल्यं, टी वैल्यू, इनोवा परीक्षणं, एफ रेशियो, सहसंबंधः, मल्टीपल कोरिलेशन, बहुवर्गीय सहसंबंध इत्यादीनां विधीनां वयं प्रयोगं कुर्मः। तेषाम् आधारेण हम प्रदत्तानां अथवा डेटा एनालिसिस प्रदत्तानां शोध प्रारूपे अंतिम अवस्थायां शोध प्रबंधस्य संभाविता अध्यायानां विभाजनं क्रियते। अंतिम रूप में हम क्या करते हैं कि हम उसका शोध प्रस्ताव का एक रूपरेखा लिखते हैं। प्रथम अध्याय, द्वितीय अध्याय, तृतीय अध्याय, चतुर्थ अध्याय, पंचम अध्याय, 6 अध्याय हैं तो 6 अध्याय, 5 है तो 5 अध्याय, ऐसे रूप में हम प्रथम अध्याय प्रायः प्रस्तावना, समस्याया आविर्भाव, उद्देश्यादीनां संभावितां निर्धारणं क्रियते प्रथमे अध्याये। द्वितीय अध्याये शोध संबंधितस्य साहित्यस्य विवरणं प्रस्तूयते। यच्च साहित्यं शोधकार्यस्य कृते शोधकर्तुः मार्गदर्शनं करोति तस्य साहित्यस्य प्रदर्शनं लेखनम् अस्मिन् क्रियते। अस्मिन् समस्या संबंधितानि शोधकार्याणि प्रदत्तानि भवन्ति। तृतीय अध्याये अनुसृत शोध प्रविधेः परिचयः दीयते। प्रयुक्त सांख्यिकीय प्रविधीनां विवरणमपि प्रस्तूयते। अस्मिन् अध्याये दत्त संकलनं, दत्तानां व्यवस्थापनं, सारणीयनं, विश्लेषणं च प्रस्तूयते। अस्मिन् अध्याये प्राकल्पनानां, चतुर्थ अध्याये प्राकल्पनानां परीक्षणम् अपि क्रियते। पंचमे अध्याये प्राप्त निष्कर्षणां विवरणं प्रस्तूयते। सहैव शोध सारांशस्य प्रस्तुतीकरणम् अपि क्रियते। अन्ते शोध प्रारूपस्य अंतिमे भागे संदर्भ सूचेः लेखनं क्रियते। अर्थात् एषां ग्रन्थानां, शोध प्रबन्धानां, शोध पत्राणाम् उपयोगं शोध कार्यस्य कृते कृतम् अकारादिक्रमेण दीयते। आधुनिक काले
सन्दर्भसूचेः विवरणम् अमेरिकादेशस्य मनोवैज्ञानिकरीत्या समग्रेऽपि विश्वे शोधसन्दर्भलेखनाय क्रियते। तत् कथ्यते APA फॉर्मेट। तस्य आधारेण APA फॉर्मेट मध्ये किं भवति? APA फॉर्मेट मध्ये पूर्वम् उपनाम दीयते, उपनाम पूर्वकं नामलेखनम्, उपनाम इत्यस्य अनन्तरं कोमा, उपनाम देन कोमा, नाम, तब कोमा के बाद बिंदी भी, एक पॉइंट वाली कोमा, तदनंतरम प्रकाशन वर्षम इन ब्रैकेट, तदनंतरम पुस्तकस्य नाम, देन कोमा, तदनंतरम प्रकाशकस्य नाम, प्रकाशकः कः, प्रकाशन स्थानम, अंतिमस्। अनेन प्रकारेण शोध प्रस्तावस्य आलेखनं क्रियते। कार्यशालायाम् अग्रिमे किं कथ्यते, अग्रिमे समये वयं कार्यशालायां शोध प्रस्तावस्य लेखनं कथं क्रियते इति प्रायोगिकं कार्यं करिष्यामः। अनेनैव अहं स्वव्याख्यानं समापयामि। अनुगृहीताः वयम् आचार्याणाम् उद्बोधनेन वस्तुतः कक्षायाम् आचार्याणां यादृशी अध्यापन शैली भवति स्म, तामेव शैलीम् अद्य पुनः वयम् एकवारं स्मृतवन्तः, दृष्टवन्तः। कथायाः माध्यमेन अत्यन्तं सरल सुबोध शैल्याम् आचार्याणां विषयस्य प्रस्तुतिः भवति स्म। कृतार्थाः वयं भवतां मार्गदर्शनेन अग्रेपि पुनः श्रोष्यामः। अधुना अस्मिन् क्रमे अहम् अद्यतन कार्यक्रमस्य अध्यक्षान् केन्द्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरस्य अद्यतन निदेशकान् आचार्य अंशधर झा महोदयान् निवेदयामि आध्यक्षीय उद्बोधनार्थम्। वस्तुतः सत्रमिदं संयुक्तं सत्रमिव अभवत्। उद्घाटन सत्रेण सह प्रथम सत्रस्यापि मार्गदर्शनम् अस्माभिः प्राप्तम्। अधुना अध्यक्षीय उद्बोधन निमित्तम् अहं प्रार्थये निदेशक वर्यान् आचार्य हंसधर झा महोदय। ओम यं शैवा समुपासते शिवेति ब्रह्मेति वेदान्तिनो बौद्धा बोधेते प्रमाण पटवः कर्तेति नैयायिकाः अर्हन् इत्यथ जैन शासनरता कर्मेति मीमांसका सोऽयं वो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः। श्री राम जय राम जय जय राम, श्री राम जय राम जय जय राम, श्री राम जय राम जय जय राम। आज के निदेशक मान्याः अद्यतन कार्यक्रमस्य संरक्षकाः देश विदेशेषु लब्धख्यातयः संस्कृतोत्थानाय बद्धपरिकराः कार्यक्रम संरक्षकाः अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य यशस्विनः कुलपतयः आचार्याः श्रीनिवास बरखेड़ी महाभागाः। अस्मिन् कार्यक्रमे मुख्यातिथिरूपेण विराजमानाः शिक्षा शास्त्रे लब्धख्यातयः समादरणीयाः प्रोफेसर सोहनलाल पांडेजी महोदयाः, परम सुहृदवर आचार्य नागेंद्र नाथ झाजी महोदयाः, विनयक ज्ञानोपेताः प्रोफेसर गोविंद पांडेजी महोदयाः, विद्या शिक्षा शास्त्रे अन्येपि शास्त्रेपि च सिद्धहस्ताः युवा आचार्याः प्रोफेसर नीलाभ तिवारी महोदयाः,
समुत्साही युवा विद्वान डॉक्टर अनूप कुमार पांडे जी महोदयाः, शिक्षा शास्त्रस्य नवोदिता विदुषी डॉक्टर रजनी वीजी महोदया, एवं च अहमिकतया भागं कार्यम् अहमिकतया स्वस्मिन् विभागे समवेताः विभागीयाः विद्वांसः कार्यक्रमेस्मिन् कार्यशालायाम् अस्मिन् भागग्रहीतारः छात्राध्यापकाः छात्राध्यापिकाः तथा अन्ये सहयोगिनः कर्मचारिणश्च। वस्तुतः अत्यन्तं सारस्वतमयः अवसरोऽयं, यतः शिक्षा भोपाल परिसरस्य शिक्षा शास्त्र विभागेन कार्यशालायाः द्विदिवसीय कार्यशालायाः अस्याः आयोजनं क्रियते। तत्र शोध प्रस्ताव लेखन विषये अनुसंधानोपकरण निर्माण विषये च छात्राणां सहभागिता भविष्यति, उपकृताः भविष्यन्ति। तत्र प्रथमे प्रकल्पे एव अद्यतन मुख्यातिथयः अस्माभिः ये संप्राप्ताः सन्ति तेषाम् उद्बोधनम् अस्माभिः श्रुतं। कथम् ओजस्विपूर्णम् उद्बोधनम् आसीत्, ज्ञानमयं छात्राणां कृते अत्यन्तं ज्ञानमयम् उद्बोधनम् आसीत्, व्याख्यानम् आसीत्। नूनमेव अस्माकं छात्राणां सौभाग्यम्, अस्माकमपि सौभाग्यं यत् एवं भूताः सम्माननीयाः इदानीं सेवानिवृत्ताः सन्ति। अस्माकं मुख्यातिथयः मुख्यवक्तारः प्रोफेसर सोहनलाल पांडे महोदयाः अस्माकं प्रार्थनाम् अङ्गीकृत्य ते कार्यक्रमेस्मिन् समयं दत्तवन्तः इति कृत्वा तेषां कृते हृदयेन कार्तज्ञं व्याहरामि। मन्ये एवमेव अस्माकं कृते समये समये तेषाम् आशीर्वादः प्राप्स्यते। अत्र च अस्मिन् प्रकल्पे ये खलु कार्यकर्तारः विद्वांसः सन्ति, सहयोगिनः सन्ति, व्यवस्थापकाः सन्ति, तेषां सर्वेषां कृते साधुवादं वितनोमि। आशासे एवमेव शिक्षाशास्त्र विभागेन नैकविध गतिविधयः भविष्यन्ति। एते प्रायः शिक्षाशास्त्र विभागे अस्माकं सौभाग्यात् प्रायः समेपि युवविद्वांसः सन्ति। तेषां समुत्साहः सर्वदैव अवलोक्यते। मन्ये एवमेव विभागस्य बहवः कार्यक्रमाः भवन्तु इति। महोदयेभ्यः अहं भूयः धन्यवादान् व्याहरामि। पुनः स्वागतभाषणेन अस्मान् उपकृतवन्तः अस्माकं शिक्षाशास्त्रविभागस्य आचार्याः प्रोफेसर् नागेन्द्रनाथ झा महोदयाः सर्वथा अस्माकं कृते प्रेरणां दास्यन्ति। एतादृशः कार्यक्रमाणाम् आयोजनार्थं तादृशाः महोदयाः, तेभ्यः अपि भूयः धन्यवादान् व्याहरामि। प्रोफेसर् नीला तिवारी महोदयाः सत्रादीनां सम्पूर्णविवरणादिकं सर्वमपि निर्माणं कृतवन्तः। एते महोदयानां उचित